ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तद्धितप्रकरणस्य तत्र अपत्याधिकारप्रकरणे भवामः। अस्य प्रकरणस्य षोडशः पाठः गतपाठः प्रवृत्तः। तस्मिन् षोडशे पाठे अस्माभिः सूत्रं पठितं सुधातुरकं च इति। तत्र सुधातुः सुधातृ इत्यस्मात् शब्दात् इञ प्रत्ययः प्रकृतेः च अकं इति अन्तादेशो भवति इति अस्माभिः तत्र पठितं। सौधातकिः इति रूपं च साधितं। ततः परम् इञ प्रत्ययस्य प्रकृतेः अकं इति अन्तादेशस्य च विषये किञ्चन वार्तिकमारब्धं। व्यासवरुडनिषादचण्डालबिम्बानां चेति वक्तव्यम् इति। तत्र वार्तिके परिगणितेभ्यः शब्देभ्यः इञ प्रत्ययोऽपि भवति, किञ्च प्रकृतेः अकं इत्यन्तादेशोऽपि भवति। ततश्च तत्र व्यास इति यः प्रथमः शब्दः पठितः वार्तिके, तं प्रथमं शब्दमादाय अस्माभिः तत्र विमर्शः कृतः। वैयासकिः इति रूपं साधितं। तत्र ऐजागमव्यवस्था अपि अस्माभिः पठिता। तदर्थं सप्तमाध्यायस्थं सूत्रं नैवाभ्यां पदान्ताभ्यां पूर्वोक्ताभ्यामैच इत्यपि अस्माभिः तत्र पठितं। ततः तत्र केचन सैद्धान्तिकाः विचाराः अपि पठिताः। नाम वृद्धिनिषेधः कुतः, तत्र सप्रयोजनं व्याख्यात्र व्याख्यातम्। गतपाठस्य अन्ते अस्माभिः पङ्क्तिः बालमनोरमायाः इत्थं व्याख्याता, या पठिता सा इत्थम् आसीत्। तेन द्वे अशीति भृतः द्व्याशीतिकः इत्यत्र संख्यायाः संवत्सरसङ्ख्यस्य च इत्युत्तरपदवृद्धिर्भवत्येव इति अस्माभिः एषा पङ्क्तिः गतपाठस्य अन्ते पठिता आसीत्। अधुना अग्रिमा पङ्क्तिः पठनीया वर्तते। एतावांश्च विचारः अस्माकं गते पाठे षोडशे पाठे प्रवृत्तः। इदानीं सप्तदशः पाठः अपत्याधिकारप्रकरणस्य भवत्यारब्धः। अस्मिन् सप्तदशपाठे आदौ तावत् व्यासवरुडनिषादचण्डालबिम्बानां चेति वक्तव्यम् इति यद्वार्तिकम् आरब्धं, तस्मिन् ये शब्दाः एतावता न विचारिताः तेषां विचारणा कर्तव्या वर्तते, तेषां सिद्धिः द्रष्टव्या वर्तते। एकस्य एव शब्दस्य एतावता व्यवस्था ज्ञाता आसीत्, व्यास इति। अग्रे शब्दाः वर्तन्ते वरुडादयः। तद्विषये व्याख्याता कथयति। किं कथयति? वरुडादयो जातिविशेषाः इति। जातिविशेषाः इमे सन्ति शब्दाः: वरुडः, निषादः, चण्डालः, बिम्बः। अतः एतेभ्योऽपि शब्देभ्यः अपत्यार्थे इञ इति प्रत्ययः भवति। किञ्च आसां प्रकृतीनाम् अकं इति अन्तादेशोऽपि भवति। तद् अस्माभिः स्मर्तव्यम्। अतः क्रमशः साक्षात् रूपाणि एव लिखति। वरुडशब्दात् इ
अकङादेशे च वारुडकिः, वरुडस्य गोत्रापत्यं पुमान् वारुडकिः, यथा वैयासकिः अथवा सौधातकिः इत्यादीनि रूपाणि साधितानि तद्वत् अत्रापि इञ प्रत्ययः आदिवृद्धिश्च। ऐचः प्रसङ्गस्तु नास्ति। एवं निषादस्य अपत्यं पुमान् नैषादकिः इति रूपं हरिवत् रूपाणि इमानि भवन्ति इति वयं जानीमः। इकारान्तः शब्दः सम्पद्यते। चण्डालस्य अपत्यं पुमान् चाण्डालकिः, एवं तत्र अयं प्रयोगः अवगन्तव्यः। बिम्बस्य अपत्यं पुमान् बैम्बकिः इति एवं रीत्या एतेभ्यः जातिवाचकेभ्यः शब्देभ्यः इञ प्रत्ययः प्रकृतेः च अकङादेशः एषु सर्वत्र अस्माभिः ज्ञातव्यः। ततः एतावानेव विशेषः तत्र अस्मिन् वार्तिके वर्तते। मूलेपि उक्तवान् वारुडकिरित्यादिः नाम एते इत्यादयः प्रयोगाः अपि अवगन्तव्याः, ये च तत्र व्याख्यात्रा उक्ताः एव। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। तत्र अष्टाध्यायीक्रमे सुधातुकञ्च इत्यस्मात् सूत्रात् अनन्तरं सूत्रं भवति गोत्रे कुञ्जादिभ्यश्चिफिङ् इति एतत् सूत्रं भवति। तत्र गोत्रे इति सप्तमी विभक्तेः एकवचनं भवति। कुञ्जादिभ्यः इति पञ्चमी विभक्तेः बहुवचनं भवति। स्फैङ् इति प्रथमा विभक्तेः एकवचनान्तं विधीयमानं भवति। कुञ्जादिभ्यः इत्यत्र विग्रहः कथमिति चेत् कुञ्ज आदिः येषां ते कुञ्जादयः, एवं खलु। नाम कश्चन गणः वर्तते सूत्रकारेण अथवा गणकारेण पाणिनिना कश्चन गणः कृतः वर्तते। तत्र केचन शब्दाः पठिताः वर्तन्ते। तस्मिंश्च गणे के शब्दाः वर्तन्ते इति एतदर्थम् एकवारम् अस्माभिः तद्गणस्थाः शब्दाः ये वर्तन्ते तेषां पाठः कर्तव्यः। कुञ्ज, ब्रध्न, द्वितीयः शब्दः कः? ब्रध्न। अग्रे शङ्ख, भस्मन्, गण, लोमन्, शठ, शाक, शुण्ड, शुभ, विपाशु, स्कन्द, स्कम्भ इति एते शब्दाः कुञ्जादिगणे पठिताः वर्तन्ते। तत्र मूले तावत् सूत्रार्थः नोक्तः। व्याख्यात्रापि किं कथयन्नस्ति चेत् स्पष्टं, नाम सूत्रार्थः एषः स्पष्टः वर्तते। तत्र अग्रे कथयति इञोपवादः, नाम इञ इत्यस्य प्रत्ययस्य अयम् अपवादो भवति इत्यर्थः। नाम तर्हि सूत्रार्थः कः? नाम गोत्रे गम्यमाने अथवा गोत्रे विवक्षिते, एवं किल। गोत्रापत्ये वाच्ये इति वा। गोत्रापत्ये वाच्ये षष्ठीसमर्थेभ्यः कुञ्जादिभ्यः प्रातिपदिकेभ्यः स्फञ् प्रत्ययः भवति। स्फञ् इति प्रत्ययः भवति, एवं किल। व्याख्याता अग्रे कथयति स्फञ् चयावितौ
नाम च्फञ् इति यः प्रत्ययः वर्तते तत्र चकारस्य ञकारस्य च इतसंज्ञा वर्तते इत्यर्थः। चन्यौ अत्र इतसंज्ञकौ स्तः। समीचीनं। तत्र कुञ्जादिगणे पठितः प्रथमः एव शब्दः वर्तते कुञ्ज। तस्मात् अस्माभिः कौञ्जायन्यः इति प्रयोगः साधनीयः वर्तते। परन्तु कौञ्जायन्यः इत्यस्य प्रयोगस्य साधनाय ततः पूर्वम् अस्माभिः इतोपि एकं सूत्रं पञ्चमाध्यायस्य अत्र पठनीयं वर्तते। तत्सूत्रमत्र पठ्यमानं वर्तते। च्फञ् इति प्रत्ययसम्बद्धं तत्सूत्रं पञ्चमाध्याये उक्तम् इति कृत्वा अत्र मध्ये तत्सूत्रं पञ्चमाध्यायस्थं स्वीकृतं वर्तते प्रसङ्गानुरोधेन प्रक्रियानुरोधेन च। तत्र सूत्रम् एवं वर्तते व्रातच्फयोरस्त्रियाम् इति। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। एतत् सूत्रं क्व पञ्चमाध्यायस्य तृतीयपादस्य त्रयोदशोत्तरशततमं सूत्रम्। तत्र सूत्रे व्रातच्फयोः इति एकं प्रथमं पदं वर्तते। द्वितीयं पदम् अस्त्रियाम् इति वर्तते। व्रातच्फयोः इत्यत्र षष्ठीविभक्तिः वर्तते। तस्य विग्रहम् अपि दर्शयति व्याख्याता। किं कथयति पश्यन्तु। व्रातश्च च्फञ्च इति कथयति अग्रे। इति द्वन्द्वाद्व्यत्ययेन पञ्चम्यर्थे षष्ठी। आदौ तु द्वन्द्वः अत्र साधनीयः। व्रातश्च च्फञ्च व्रातच्फयौ तयोः व्रातच्फयोः इति। एवं किल। एवञ्च अत्र षष्ठी विभक्तिः वर्तते। परन्तु कस्मिन् अर्थे एषा षष्ठी विभक्तिः वर्तते? किमेषा स्थानषष्ठी वा अथवा सम्बन्धषष्ठी वा अथवा अन्या काचित् षष्ठी वा इति चेत् न। तत्र उच्यते इति व्यत्ययेन पञ्चम्यर्थे षष्ठी। नाम व्यत्ययेन एषा षष्ठी पञ्चम्यर्थे वर्तते इति। एवं खलु। व्यत्ययो बहुलमिति व्यवस्था अस्माभिः तत्र पूर्वं श्रुता वर्तते। व्यत्ययो बहुलम् इत्यत्र विस्तरेण पठिष्यते इति तु उक्तमेव। तदाह किमाह व्रातवाचिभ्य इति। नाम सूत्रार्थं पश्यन्तु। आम्, अपि च निषेधोऽपि कश्चन उक्तः अस्ति खलु। अस्त्रियाम् इत्यपि उक्तं खलु। न स्त्री अस्त्री, तस्याम् अस्त्रियाम् इत्यपि तत्र अस्माभिः ज्ञातव्यम्। सूत्रार्थं कथयति। किं कथयति? व्रातवाचिभ्यः च्फयन्तेभ्यः। विषयद्वयमस्ति अत्र। तत्र व्रातवाचकाः सन्ति ये शब्दाः च्फयन्तेभ्यश्च इत्युच्यते। व्रातवाचकाः शब्दाः के सन्ति, तेषां कानि उदाहरणानि सन्ति, तत्तु सर्वम् अग्रे चर्चयिष्यते यदा पञ्चमाध्यायप्रसङ्गः अग्रे तद्धितेषु आगमिष्यति। सद्यः अस्माभिः च्फञ् प्रत्ययेन यावान् सम्बन्धः एतेन सूत्रेण वर्तते। केन? व्रातच्फयोरस्त्रियाम्। तत्र च्फयमादाय एव यदुदाहरणं सम्भवति तत्र अस्य सूत्रस्य व्रातच्फयोः इत्यादिसूत्रस्य किं कार्यं वर्तते तद् वयं द्रक्ष्यामः। कथयति तदेव सूत्रं पश्यन्तु। सूत्रार्थं पश्यन्तु। व्रातवाचिभ्यः च्फयन्तेभ्यः च स्वार्थे ञः स्यात्। नाम ञः इति प्रत्ययः भवति। कस्मिन् अर्थे? स्वार्थे। नाम च्फयन्ताः सन्ति ये शब्दाः
अथवा व्रातवाचकः व्रातवाचकानाम् अत्र प्रसङ्गः न चर्च्यते इत्युक्तमेव। स्फयन्ताः सन्ति ये शब्दाः, तेषां स्फयन्तानां शब्दानां यः अर्थः भवति तस्मिन् अर्थे एव अत्र तेभ्यः स्फयन्तेभ्यः ञः इति प्रत्ययः भवति। नाम भिन्नः अर्थः यः कोऽपि न भवति एतस्य प्रत्ययस्य योजनेन। स्फयन्तानां यः अर्थः स एव अर्थः ज्ञान्तानां, नाम अत्र ज्ञ इति प्रत्ययः यः क्रियते तदन्तानामपि स एव अर्थो भवति इति। अतः तत्र उच्यते स्वार्थे ञः प्रत्ययो भवति इति। कुतः एतत् सूत्रं प्रति ञ इति लब्धम् इति चेत् तत्रैव पञ्चमाध्याये अष्टाध्याय्याः क्रमे इतः पूर्वं सूत्रं पठ्यते। तत् कथयति व्याख्याता किं कथयति, पूङाञ्ञो ग्रामणी पूर्वात् इति इत्यतः ञ इत्यनुवर्तते। नाम तस्मात् सूत्रात् अत्र ञ इत्यस्य प्रत्ययस्य अनुवर्तनं भवति इत्यर्थः। अग्रे कथयति, स च स्वार्थिकः, नाम सः स्वार्थे एव, स्वस्य अर्थः स्वार्थः, तस्मिन् स्वार्थे एव प्रयुज्यते इति। कुतः सः स्वार्थिकः कथयति, ज्ञादयः प्राग्गुणः इति स्वार्थिकेषु परिगणनादिति भावः इति। नाम ज्ञादयः ये सन्ति प्रत्ययाः क्व तत्र पञ्चमाध्याये ततः आरभ्य प्राग्गुणः, नाम उन् इत्यस्मात् पूर्वं ये प्रत्ययाः पठिताः वर्तन्ते तेषाम् अथवा ये प्रत्ययाः सन्ति तेषां परिगणनं स्वार्थे कृतं वर्तते। नाम स्वार्थे एव ते प्रत्ययाः भवन्ति। तत्परिगणनम् अपि अग्रे ज्ञास्यते। अग्रे अग्रे केन वचनेन केन प्रामाण्येन इदं परिगणनं क्रियते तदपि अग्रिमेषु प्रकरणेषु स्फुटं भविष्यति। भवतु। एवं तर्हि तत्र सूत्रार्थः अस्माभिः दृष्टः। तत्र उक्तं न तु स्त्रियाम् इति। न तु स्त्रियाम् इति प्रतिषेधः तत्र यथा प्रवृत्तः सोऽपि अस्माभिः दृष्ट एव। नाम अस्त्रियाम् इति पदनिवेशद्वारा अयम् अर्थः लभ्यते, अयं निषेधो लभ्यते इत्यर्थः। अग्रे कथयति, कौञ्जायन्य इति तत्र मूले उदाहृतं, किमुदाहृतं, कौञ्जायन्यः इति। तर्हि विग्रहं दर्शयति व्याख्याता। कुञ्जस्य गोत्रापत्यम् इति विग्रहः। यतः गोत्रे इत्युक्तमेव खलु। गोत्रञ्च किं भवति, अपत्यं पौत्रप्रभृतिगोत्रम् इति वयं जानीमः। एवं तर्हि अग्रे कथयति, गोत्रस्य कुञ्जस्य गोत्रापत्यम् इति विग्रहः, नाम इति एषः विग्रहः वर्तते। एवं खलु। तर्हि कुञ्ज ङस् इति षष्ठ्यन्तात् तस्यापत्यम् इत्यस्मिन् अर्थे, नाम गोत्रापत्यार्थे च्फञ्, नाम च्फञ् प्रत्ययः क्रियते। केन? गोत्रे कुञ्जादिभ्यश्च्फञ्, कुञ्जादिगणे एषः कुञ्जशब्दः पठितः इति कृत्वा च्फञ् इति प्रत्ययो भवति। कुञ्ज ङस् च्फञ्, ङसो लोपः प्रातिपदिकसंज्ञत्वात् कुञ्ज च्फञ्। अग्रे उच्यते च्फञ् चञावितौ इति उक्तमेव। तर्हि चञौ यदि इति संज्ञकौ तर्हि चञः किमवशिष्यते इति चेत् अ इत्येव अवशिष्यते। तर्हि का स्थितिः जायते? नैव, अ नावशिष्यते, फ इति अवशिष्यते। चकारस्य इति संज्ञा अपि च ञ इत्यस्यापि इति संज्ञा भवति। एवं खलु। फ इति अवशिष्यते। अतः कुञ्ज फ चञ्ञित् इति कृत्वा तद्धितेष्वचामादेः इत्यनेन तत्र आदिवृद्धिः भवति। कुञ्ज इत्यत्र विद्यमानः यः उकारः
तस्य स्थाने औकारः आयाति। कौञ्ज फ। तदनन्तरम् आयने यीनीयः फडखजगां प्रत्ययादीनाम् इत्यनेन सूत्रेण फकारस्य स्थाने आयन् इति आदेशो भवति। अतः कुञ्ज आयन इति। फकारस्य अकारस्तु तथैव तिष्ठति। कुञ्ज इत्यत्र जकारोत्तरवर्तीयः अकारः तस्य लोपः भवति। कुञ्ज कौञ्ज आयन मेलनेन कौञ्जायन इति स्थितिः जायते खलु। कौञ्जायन इति इत्यत्रैव कथयन्नस्ति। किं कथयति? आदिवृद्धिः कृता एव अस्माभिः आदिवृद्धिः। ततो ञः नाम ञ इति प्रत्ययः भवति। सोऽपि कृतः। आदिवृद्ध्यानन्तरं किं रूपं लभ्यते? चफ इत्यादिकं कृत्वा कौञ्जायन इति अकारान्तः प्रयोगः लभ्यते। तदनन्तरं कथयन्नस्ति ततः ञः अर्थात् व्रातच्फयोर्स्त्रियाम् इत्यनेन च्फयन्तात् स्वार्थे ञ इति प्रत्ययः। अतः का स्थितिः जायते? कौञ्जायन या इति स्थितिः जायते। तत्र अग्रे कथयति, मम हस्ते यत् प्रकाशनं वर्तते तत्र कथयति यकारः इत् सः दोषः जातः अस्ति। यदि भवतां सविधे अपि एवं पाठः वर्तते तर्हि तं पाठं परिष्कुर्वन्तु। ञ इति प्रत्यये नाम स्वार्थे यः प्रत्ययः कृतः तत्र यकारः इति संज्ञकः न, अपि तु ञ इति वर्णः चवर्गपञ्चमः वर्णः तत्र इति संज्ञकः अस्ति। अतः तत्र ञकारः इति संज्ञकः इति वक्तव्यम्। अतः इदं परिष्कुर्वन्तु। यदि ञकारः इत्येव अस्ति तर्हि तु क्लेशो नास्ति। तर्हि का स्थितिः जाता? कौञ्जायन य। ततः परं यस्येति च इत्यनेन कौञ्जायन इत्यत्र विद्यमानः यः नकारोत्तरवर्ती अकारः तस्य लोपः भवति। का स्थितिः जायते? कौञ्जायन य मेलनेन कौञ्जायन्य इति सिद्धं भवति। इदानीं कौञ्जायन्य इत्यस्मात् तत्र सुप्रत्ययः सस्ये ऋत्वे विसर्गे सति कौञ्जायन्यः इति रूपं सिद्ध्यति। एवं तर्हि कुञ्जस्य गोत्रापत्यं कौञ्जायन्यः इति भवति। एवं खलु। एवं तर्हि तत्र अन्येपि शब्दाः सन्ति पठिताः गणे। गणपाठः अस्माभिः दृष्टः खलु। अपरः शब्दः अस्ति तत्र ब्रध्न इति। तस्य उदाहरणम् अग्रे दर्शयिष्यति एषः। तत्र आदौ किमपि कथयन्नस्ति व्याख्याता मूले च। किं कथयति? तद्राजत्वादिति। मूले किमुक्तं? बहुत्वे तद्राजत्वा लुग् वक्ष्यते। अग्रे काचित् विशिष्टा व्यवस्था उक्ता भविष्यति। नाम तद्राजसंज्ञकानां प्रत्ययानां बहुवचने तत्र लुक् भवति, एकवचने तु न। कथयति व्याख्याता स्पष्टीकुर्वन्, ज्ञादयस्तद्राजाः इति वचनादिति भावः। नाम ज्ञादयः केचन प्रत्ययाः वर्तन्ते, ते प्रत्ययाः तद्राजसंज्ञकाः उक्ताः वर्तन्ते। कञ्चन प्रयोजनविशेषम् आदाय तेषां तद्राजसंज्ञा उक्ता वर्तते। अग्रे कथयति, मूले लुग् वक्ष्यते इति व्याख्याता कथयति। केन वक्ष्यते तत् कथयति। तद्राजस्य बहुश्रुतेनैवा स्त्रियाम् इति एकं सूत्रम् अग्रे पठिष्यते। तेन सूत्रेण तद्राजसंज्ञकानां लोपः वक्ष्यते अग्रे इत्यनेन इति शेषः। नाम इत्यनेन सूत्रेण लोपः भवति। अतः तत्र बहुवचने नाम कौञ्जायन्यः इति ञ प्रत्यययुक्तः प्रयोगः तु सिद्ध्यति, परन्तु बहुवचने तत्र ञ इति प्रत्ययस्य श्रवणं न स्यात्।
तत्र तु ञ इति प्रत्ययस्य तद्राजस्य बहुश्रुतेनैव स्त्रियाम् इत्यनेन तद्राज यतः कुतः यतः तद्राजसंज्ञकः एषः ञ प्रत्ययः तस्य तद्राजसंज्ञकत्वात् लोपः स्यात्। अतः बहुवचने तु कौञ्जायन्याः इति रूपं न स्यात्, कौञ्जायनाः इति रूपमेव स्यात् इति। अस्तु, अग्रिमं शब्दं वयं पश्यन्तः स्मः गणे ब्रध्न इति। ब्रध्न सूर्यस्यापि नाम भवति, अर्कवृक्षस्य मूलस्य अपि ब्रध्न इति व्यवहारो वर्तते। एवं किल। कुञ्जशब्दस्यापि अर्थं भवन्तः कोशे द्रष्टुं शक्नुवन्ति। बहुषु अर्थेषु अयं शब्दः प्रयुक्तो भवति। आम्, किं कथयति? प्रयोगः कः? ब्राध्रायन्यः इति। तर्हि कथं विग्रहं दर्शयति? ब्रध्नस्य गोत्रापत्यम् इति विग्रहः। ब्रध्नस्य गोत्रापत्यम् इत्येवं रीत्या अत्र विग्रहः कर्तव्यः भवति। स्फयादिपूर्ववत् इति। स्फयादयः एते पूर्वदेव भवन्ति। नाम गोत्रे कुञ्जादिभ्यश्चफञ् ब्रध्न चफञ् ब्रध्न फ आदिवृद्धि ब्राध्न फ आयनादेशः ब्राध्न आयन भत्वात् अलोपः ब्राध्न आयन ब्राध्नायन ब्राध्नायन इत्यस्मात् इति चफयन्तात् व्रातच्फयोरस्त्रियाम् इत्यनेन ञ प्रत्ययः ञः इति प्रत्ययः तस्य य अवशिष्यते। पुनः ब्राध्नायन इत्यत्र नकारोत्तरवर्तीयः अकारः तस्य लोपः भवति। ब्राध्नायन्यः इति रूपं सिद्धं भवति। एवं किल। अग्रे कथयति ञविधौ व्याख्यातारं पश्यन्तु। अन्येपि शब्दाः एवं तत्र अवगन्तुं शक्यन्ते। शङ्खशब्दः दृश्यते अग्रे कुञ्जादिगणे, अतः शाङ्खायन्यः। एवं भस्मन् दृश्यते, भास्मन्यः। गणशब्दः दृश्यते, गाणायन्यः। एवमेव अन्येपि वर्तन्ते, शाठायन्यः, शाकायन्यः, शौभायन्यः, एवं रीत्या। अस्तु, अग्रे किं कथयति व्याख्याता तत् पश्यन्तु। ञविधौ अस्त्रियाम् इत्यस्य प्रयोजनमाह। ञविधौ अस्त्रियाम् इत्यस्य प्रयोजनम् अधुना कथयति। किं कथयति? स्त्रियां कौञ्जायनीति इति मूले उक्तं खलु। स्त्रियां कौञ्जायनी, कुञ्जस्य अपत्यं स्त्री इति विग्रहो भवति। अपत्यं नाम तदेव गोत्रापत्यमेव खलु। खलु कथयति स्त्रीत्वात् इह न ञ प्रत्ययः इति भावः। एवं खलु। तर्हि का स्थितिः जायते? कौञ्जायन इति खलु लभ्यते। नाम कुञ्जशब्दात् स्फञ् प्रत्यये सति मूलप्रातिपदिकं किं लभ्यते? कौञ्जायन इति। तर्हि कौञ्जायन इति अकारान्तः शब्दः लब्धः। तत्र अकारान्तत्वात् टापः प्रसक्तिः भवति। अतः व्याख्याता कथयति अदन्तत्वात् इह टापमाशङ्क्याः। नाम अदन्तत्वम् अस्ति, अतः टाप् स्यात् इति आशङ्काम् उत्पाद्य कथयति। किं कथयति? गोत्रत्वेन इति उपरि उक्तं। गोत्रत्वेन जातित्वान् ङीष्। नाम गोत्रत्वेन अत्र अस्य जातित्वम् अस्ति इति कृत्वा अत्र ङीष् प्रत्ययः भवति। एवं खलु। गोत्रत्वेन कथं ङीष्? तदेव अस्माभिः जातेरस्त्रीविषयादयोपधात् इति पठितं खलु। तत्र जातेः गोत्रञ्च चरणैः सह इति खलु पठितं। तद्गोत्रं प्रकृते अस्ति वा न वा इति एकवारं जातेरस्त्रीविषयादयोपधात् इति सूत्रं गत्वा पश्यन्तु, स्पष्टः विषयः भविष्यति। तत्रत्यञ्च उदाहरणमपि द्रष्टुं शक्नुवन्ति।
अतः प्रकृते तेन सूत्रेण ङीष् इति प्रत्ययो भवति इत्यर्थः। समीचीनम्। अग्रे किं कथयति? कृते तु ञप्रत्यये, नाम ञप्रत्ययः यदि अत्र स्यात्, केन? व्रातच्भयोरस्त्रियां, नाम अत्र अस्त्रियाम् इति प्रतिषेधः यदि न स्यात् तर्हि किं स्यात् तद् कथयति। कृते तु ञप्रत्यये योपधत्वात्, तर्हि योपधत्वं लभ्येत। जातिलक्षणङीषभावे टाप् स्यात् इति भावः। जातिलक्षणे जातिलक्षणङीष् अत्र न प्रवर्तेत। कुतः? तत्र अयोपधात् इत्युक्तं। कुत्र? जातेरस्त्रीविषयादयोपधात् इति। अतः टाप् प्रत्ययः स्यात्, अनिष्टः प्रयोगः प्रसक्तः स्यात्, ञ इति प्रत्ययस्य यकारस्य श्रवणमपि स्यात्। नाम कौञ्जायन्या इति अनिष्टः प्रयोगः स्यात्। प्रयोगस्तु कौञ्जायनी इत्येव अपेक्षितः वर्तते। अयोपधात् इति च विषयः अस्माभिः तत्र प्रत्युदाहरणपूर्वकं स्त्रीप्रत्ययप्रकरणे जातेरस्त्रीविषयादयोपधात् इत्यत्र विस्तरेण पठितः विषयः। ततः अग्रे कथयति। च्फञ् विधौ, व्याख्यातारं पश्यन्तु, च्फञ् विधौ गोत्रग्रहणस्य प्रयोजनमाह इति। एवं किल? च्फञ् विधौ यद् गोत्रग्रहणं कृतं वर्तते क्व सूत्रे, गोत्रे कुञ्जादिभ्यश्च्फञ्, तत्र गोत्रे गोत्रापत्ये विवक्षिते एव इति खलु उच्यते। तस्य प्रयोजनं कथयति। किं कथयति मूले? अनन्तरापत्ये कौञ्जिरिति नडा कौञ्जि एतावानेव विचारः। नडादिभ्यः फक् इति तु अग्रे वर्तते। अनन्तरापत्ये कौञ्जिः इति नाम गोत्रापत्यार्थे गम्यमाने एव च्फञ्, अथवा गोत्रापत्ये विवक्षिते एव च्फञ्। तत्र अनन्तरापत्यं यद्वर्तते, नाम प्रथमस्य पुरुषस्य साक्षात् पुत्रः, सः तु कौञ्जिः इत्येव। तत्र तु कुञ्ज इत्यस्य शब्दस्य अकारान्तत्वात् अत इञ इत्यनेन सूत्रेण इञ इति एव प्रत्ययः भवति। च्फञ् इति प्रत्ययस्तु गोत्रापत्ये विवक्षिते भवति, अतः विशेषेण गोत्रे इति ग्रहणं। गोत्रे कुञ्जादिभ्यश्च्फञ् इत्यत्र कृतम्। एवं खलु इति एतावान् विशेषः एतत् सूत्रगतः वर्तते। गोत्रे कुञ्जादिभ्यश्च्फञ् इति, अपि च व्रातच्फयोरस्त्रियाम् इत्यत्र। इदानीं वयं तत्र अग्रिमं सूत्रं प्रति गच्छामः। अष्टाध्याय्यां गोत्रे कुञ्जादिभ्यश्च्फञ् इत्यतः अनन्तरं साक्षात् सूत्रं वर्तते नडादिभ्यः फक् इति। तत्र नड आदौ येषां ते नडादयः, बहुव्रीहिः समासः। नडादिभ्यः इति पञ्चमी विभक्तेः एकवचनान्तः प्रयोगो भवति। फक् इति विधीयमानं प्रथमान्तं वर्तते। एवं खलु अयमपि कश्चन गणः। तत्र अस्मिन् गणे के शब्दाः सन्ति पठिताः तद्विषये वयम् इदानीम् एकवारं गणे दृष्टिपातं करिष्यामः। तत्र शब्दाः ये वर्तन्ते ते क्रमशः मया पठ्यन्ते अस्माकं परम्परानुरोधेन। तत्र कानिचन गणसूत्राणि अपि सन्ति, तानि अपि पठिष्यन्ते।
गणे शब्दानां पाठः इत्थं कृतः। नड, चर, वर, बक, मुञ्ज, इतिका, इतिशा, उपक, एक, लमक। गणसूत्रमस्ति शलङ्कुशलङ्कञ्च। तदनन्तरं सप्तल, वाजप्य, तिक, अग्निशर्मन् वृषगणे इति गणसूत्रं किञ्चन। ततः परं प्राण, नर, सायक, दास, मित्र, द्वीप, पिङ्गर, पिङ्गल, किङ्कर, किङ्कल, कातर, कातल, काश्यप, कुश्यप, काश्य, काल्य, काव्य, अज, अमुष्य, अमुष्म। कृष्णरणौ ब्राह्मणवासिष्ठे इति गणसूत्रम्। अग्रे शब्दाः अमित्र, लिगु, चित्र, कुमार, क्रोष्टुक्रोष्टञ्च इति अग्रिमं गणसूत्रमस्ति। अग्रे लोह, दुर्ग, स्तम्भ, शिंशप, अग्र, तृण, शकट, सुमनस्। ततः सुमत, मिमत, ऋच, जलन्धर, अध्वर, युगन्धर, हंसक, दण्डिन्, हस्तिन्, पिण्ड, पञ्चाल, चमसिन्, सुकृत्य, स्थिरक, ब्राह्मण, चटक, बदर, अश्वल, खरप, लङ्क, इंध, अस्र, कामुक, ब्रह्मदत्त, उदुम्बर, शोण, अलोह, दण्डप इति नडादिः। एते शब्दाः आचार्येण नडादिगणे पठिताः। अस्तु, इदानीं व्याख्याता किं कथयति तत् पश्यामः। इयोपवादः इति कथयति। ततः पूर्वम् उपरि उक्तं, नाम मूले उक्तं गोत्र इत्येव, नाम गोत्रे इत्येव गतसूत्रात्। कस्मात्? गोत्रे कुञ्जादिभ्यश्च फञ् इत्यस्मात् सूत्रात् गोत्रे इत्यस्य अनुवर्तनं भवति इत्यतः। नाम नडादिगणपठितेभ्यः शब्देभ्यः फक् प्रत्ययः गोत्रापत्यार्थे भवति इत्यर्थः। एवं खलु। अग्रे व्याख्यात्रा उक्तम् इयोपवादः, नाम इय इत्यस्य प्रत्ययस्य अयम् अपवादो भवति इति। अग्रे कथयति अनन्तरो नाडिरिति। ततः पूर्वं प्रयोगसिद्धिः कर्तव्या अस्माभिः मूले। किमुक्तं? नाडायनः। तर्हि नडः कश्चन, तस्य गोत्रापत्यं पुमान् नाडायनः भवति। अन्यां प्रक्रियां भवन्तः जानन्ति एव। नडशब्दात् फक्, फकः फ अवशिष्यते। तस्मिन् फकारे यः फ इति व्यञ्जनं, यद् फ इति व्यञ्जनं, तस्य आयन्नादेशः आदिवृद्धिः किति च इत्यनेन नाडायनः इति प्रयोगः सिद्ध्यति। एवं किल? द्वितीयः शब्दः चर अस्ति गणे, अतः चरशब्दात् फकि सति चारायणः खलु। एवं वरशब्दात् वारायणः, बकशब्दात् बाकायनः, मुञ्जशब्दात् मौञ्जायनः, इतिकशब्दात् ऐतिकायनः, इतिशब्दात् ऐतिशायनः। एवं तत्र तत्र गणे ये शब्दाः वर्तन्ते तेषां पाठः कर्तुं शक्यते। प्रसिद्धान् शब्दान् पठन् अस्मि। यथा युगन्धर, यौगन्धरायणः, जलन्धर, जालन्धरायणः, जलन्धरः अपि कश्चन आसीत् खलु। एवम् उदुम्बर, औदम्बरायणः, एतादृशाः प्रयोगाः सिद्ध्यन्ति खलु। पञ्चाल, पाञ्चालायनः, अमुष्य, आमुष्यायणः। एवं रीत्या तत्र सन्ति केचन विशिष्टाः शब्दाः गणे। वस्तुतः पाणिनेः गणपाठे, समग्रेपि गणपाठे
अत्यन्तं विशिष्टानां प्रयुक्तानां शब्दानाम् अर्थः कः, कस्मिन् अर्थे ते शब्दाः प्रयुक्ताः वर्तन्ते इत्यपि अनुसन्धानस्य कश्चन विषयः वर्तते। तदर्थम् अस्माभिः समग्रेपि भूमण्डले पाणिनेः ग्रन्थपाठसम्बद्धाः अर्थाः द्रष्टव्याः। तान् ग्रन्थपाठस्थान् शब्दान् दृष्ट्वा वाङ्मये चेत् ते प्रयोगाः क्व लभ्यन्ते ततः अन्विष्य अष्टाध्याय्याः पाठकेभ्यः सारल्याय अर्थावगमनाय इदमपि एकम् अनुसन्धानकार्यं भवितुमर्हति इति चिन्त्यते कदाचित् मया। अस्मिन् विषये मातृकाः अपि मेनुस्क्रिप्ट्स् अपि उपलब्धाः सन्ति देशे, अतः तत्रापि कश्चन कार्यं कर्तुं शक्नोति। अस्तु, सः विषयः भिन्नः भवति, वयं प्रकृतमनुसरामः। आम्, तर्हि नाडायनः चारायणः इत्यादीनि रूपाणि गोत्रापत्यार्थे भवन्ति इति दृष्टम् अस्माभिः। नडादिभ्यः फक् इति सूत्रम् अस्माभिः भवन्तः स्मरेयुः संज्ञाप्रकरणे। तदन्तविधिपठनसमये तत्रापि वार्तिकद्वयं यत् पठ्यते तत्र चर्चितं भवति। समासप्रत्ययविधौ प्रतिषेधः, उगितवर्णग्रहणवर्जं, समासप्रत्ययविधौ प्रतिषेधः इत्यादिषु वयं पठामः। तस्य साक्षात् पठनं सूत्रस्य अद्य कृतं भवतु। कथयति अनन्तरो नाडिः, कथयति व्याख्याता, अनन्तरापत्यस्य गोत्रत्वाभावात्, अनन्तरापत्यभूतः यः भवति साक्षात् प्रथमपुरुषस्य अपत्यं, तस्य गोत्रत्वं तु न भवति। गोत्रं तु अपत्यं पौत्रप्रभृतिगोत्रं, पौत्रादिभ्यः आरभ्य गोत्रसंज्ञा भवति। कथयति भगभावे इयेव, नाम इय इत्येव इत्यर्थः, इयेवेत्यर्थः, नाम इय इति प्रत्ययः एव भवति अकारान्तत्वात्। तत्र अत इय इत्यनेन सूत्रेण नाडिः, यथा दक्षस्य अपत्यं पुमान् दाक्षिः, तद्वत् नडस्य अपत्यं पुमान् नाडिः इत्येव प्रयोगः अस्माभिः साध्यते। एवं खलु। तत्र अग्रे कथयति हरितादिभ्यो ञः इत्यादि स्पष्टम्। ओहो, अग्रिमं सूत्रं खलु वर्तते। अस्तु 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 अस्तु। तर्हि नडादिभ्यः फग इति सूत्रस्थः विषयः अत्र सम्पन्नः भवति। यद्यपि नडादिगणे तावत् तत्र कानिचन गणसूत्राणि अपि पठितानि। तेषु गणसूत्रेषु काचित् विशिष्टा व्यवस्था अपि दृश्यते। सा व्यवस्था तत्र तत्र प्रसङ्गानुरोधेन अग्रिमेषु प्रकरणेषु कदाचित् ग्रन्थकारेण कथयेयुः, अतः तद् अग्रे एव स्पष्टीभविष्यति। भवतु, इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। तत्र हरितादिभ्यो ञः, व्याख्याता किं कथयति, हरितादिभ्यो ञः इत्यादि स्पष्टमेव। नाम अस्य सूत्रस्य व्याख्यानमेव न कृतवान् व्याख्याता, नाम मूले एव यावान् विषयः उक्तः सः विषयः स्पष्टः वर्तते। तत्र किमपि व्याख्यातव्यमिति नास्ति, मूलेन एव तस्य व्याख्यानं स्वयमेव स्फुटं भवति इति। भवतु, व्याख्यात्रा त्यक्तं, परन्तु वयं तु पठिष्यामः। सूत्रं वर्तते हरितादिभ्यो ञः इति। तत्र हरितादिभ्यः इति पञ्चमी विभक्तेः बहुवचनान्तः शब्दः। हरित आदिः येषान्ते हरितादयः इति। तेभ्यः कथयति ऐ इति, नाम तत्र हरितादिभ्यः इति पञ्चम्यन्तमस्ति। अयः, अयः इति पञ्चमी विभक्तेः एकवचनं वर्तते। समीचीनं। तत्र
नडादिभ्यः फक् इत्यस्मात् सूत्रात् फक् इत्यस्य अनुवर्तनं भवति। तस्यापत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च इति सर्वम् अनुवर्तते एव। एवं खलु। तत्र सूत्रार्थं कथयति व्याख्यातारं पश्यन्तु, मूले पश्यन्तु। व्याख्याता तु न किमपि उक्तं। किं कथयति? एभ्यः अयन्तेभ्यः यूनि फक् इति। नाम हरितादिगणे पठिताः सन्ति ये शब्दाः, तेभ्यः शब्देभ्यः यून्यपत्ये वाच्ये नाम युवापत्ये वक्तव्ये फक् प्रत्ययः भवति इति। एवं खलु। अत्रापि गणचर्चा अस्ति इति कृत्वा अस्माभिः हरितादिगणे पठिताः सन्ति ये शब्दाः, तेषां सकृत्पाठः कर्तव्यः। एवं खलु। अतः तत्र शब्दाः एवं वर्तन्ते: हरित, किन्दास, वह्यस्क, अर्कजूष, अर्कलूष, बध्ययोग, विष्णुवृद्ध, प्रतिबोध, रचित, रथीतर, रथंतर, गविष्ठिर, निषाद, शबर, अलस, मठर, मृडाकु, सृपाकु, मृदु, पुनर्भू, पुत्र, दुहितृ, ननान्द्र, परस्त्री, परस्त्री परशुञ्च। एवं रीत्या तत्र एषः हरितादिगणः वर्तते। हरिदादिगणः यः वर्तते सः गणः बिदाद्यन्तर्गणः भवति। नाम बिदादिगणः एकः वर्तते। तत्र अन्रष्यानन्तर्ये बिदादिभ्यो यङ्। तत्र अचिरेण एव वयं तत् सूत्रमपि पठिष्यामः। तत्र सूत्रक्रमः एवं भवति। भवतां पुरतः अष्टाध्यायी स्यादेव। हरितादिभ्यो यः, ततः यञोश्च, ततः शरद्वच्छुनकदर्भाद् भृगुवत्साग्रायणेषु, ततः द्रोणपर्वतजीवन्तादन्यतरस्यां, ततः अस्ति अनृष्यानन्तर्ये बिदादिभ्यो यङ् इति। तर्हि बिदादिगणः एकः अस्ति। बिदादिगणस्य अन्तः एते हरितादयः पठिताः वर्तन्ते। हरितकिन्दास वह्यस्क इत्यादयः। समीचीनम्। अतः तत्र मूलेपि कथयिष्यति। नाम हरितादयः के वर्तन्ते, परन्तु तत्र स्पष्टतार्थम् आदौ एव अस्माभिः तेषां शब्दानां पाठः कृतः। अस्तु, तर्हि किं कथयति सूत्रार्थं पश्यन्तु। एभ्यः नाम बिदादिगणे पठिताः ये हरितादयः, तेभ्यः शब्देभ्यः कीदृशेभ्यः? अयन्तेभ्यः शब्देभ्यः युवापत्यार्थे कथयति। यूनि इति कथयति, परन्तु तस्य अर्थः कः? युवापत्यार्थे खलु। जीवत्वंशे युवा भ्रातृजायसि वान्यस्मिन् सपिण्डे स्थविरतरे जीवति इति यत् सूत्रत्रयं युवसंज्ञाविधानपरकम् अस्माभिः पठितं तत् स्मर्तव्यं खलु। अतः किं कथयति? युवापत्यार्थे यूनि फक् नाम अयन्तेभ्यः एतेभ्यः युवापत्यार्थे अर्थात् यूनि अर्थात् युवापत्यार्थे फक् इति प्रत्ययो भवति। प्रयोगः साधनीयः। हारितायनः इति प्रयोगः साधनीयः खलु। तर्हि तत्र हरितस्य युवापत्यम् इति विग्रहः कर्तव्यः, अर्थात् हरितस्य प्रपौत्रः इत्यर्थः। हरितज्ञस् इत्यवस्थायां तत्र सूत्रं पठिष्यते यत् अनृष्यानन्तर्ये बिदादिभ्यो यङ् इति पठिष्यमाणसूत्रम् अस्ति। तेन सूत्रेण ऐ प्रत्ययः भवति। एवं खलु। इदानीं तत्र
अनृष्यानन्तर्ये बिदादिभ्यो ञि इति यत् सूत्रं वर्तते, तेन तु गोत्रार्थे ऐ प्रत्ययः क्रियते। बिदादिभ्यः प्रातिपदिकेभ्यः गोत्रे ऐ प्रत्ययः भवति। अनृषिवाचिभ्यः अनन्तरापत्ये, एवं रीत्या तस्य अर्थः अग्रे पठिष्यते। परन्तु युवसंज्ञकः प्रत्ययः तत्र गोत्रसंज्ञकात् गोत्रप्रत्ययान्तात् विधेयः इत्यपि अस्ति खलु, अस्माभिः पूर्वं पठितं। परन्तु तत्र विशेषविध्यभावे साक्षात् मूलप्रकृतेः अपि गोत्रसंज्ञकः प्रत्ययः भवति, युवापत्यार्थकः प्रत्ययः भवति। अथवा तत्र गोत्रसंज्ञकः प्रत्ययस्तु भवत्येव। यथा नडादिभ्यः पक् इत्यत्र गोत्रापत्यार्थे एव फक् प्रत्ययः विहितः। तत्र युवसंज्ञकार्थः प्रत्ययः तु गोत्रसंज्ञकान्तात् भविष्यति इति खलु। तत्र गोत्राद्यून्यस्त्रियाम् इति खलु पठितं। तत्र कः अर्थः? यून्यपत्ये गोत्रप्रत्ययान्तादेव अपत्यप्रत्ययः स्यात् इति तत्स्मर्तव्यं। युवापत्यार्थकः प्रत्ययः यदि कर्तव्यः तर्हि सः गोत्रप्रत्ययान्ताद् भवति इत्यर्थः। एवं किल। अतः प्रकृते अनृष्यानन्तर्ये बिदादिभ्यो इत्यनेन सूत्रेण आदौ ऐ प्रत्ययः गोत्रार्थपरकः। एवं खलु। अतः का स्थितिः जायते? हरित ऐ एवं खलु। आदिवृद्धिः भवति। हारित अ भत्वात् अकारलोपः, हारित् अहारित इति। अस्मात् इदानीम् अहारित इति अस्ति अयन्तं, यतः ऐ इति अस्य अन्ते अस्ति। अस्मात् अयन्तात् युवापत्यार्थे गम्यमाने फक् प्रत्ययः भवति। केन? हरितादिभ्यो ञः। अतः हारित फक् आयनादेशः, हारितायन सुप्रत्ययः सस्य ऋत्वे विसर्गे सति हारितायनः इति प्रयोगो भवति सिद्धः। समीचीनम्। अत्र कथयति किमपि मूले पश्यन्तु। एवमेव अन्यानि अपि रूपाणि अस्माभिः अवगन्तुं शक्यन्ते तत्र। यथा हरितादिगणं पश्यन्ति यदि किन्दास इति अस्ति, कैन्दासायनः। वह्यस्क इति अस्ति, बाह्यस्कायनः। अर्कजूष इति अस्ति, आर्कजूषायणः इति इमे अपि प्रयोगाः अस्माभिः द्रष्टव्याः। भवतु। अग्रे किं कथयति मूले तत् पश्यन्तु। इह गोत्राधिकारेऽपि सामर्थ्यात् यूनि अयम्। एवं खलु। नाम प्रकृते गोत्राधिकारः प्रवर्तते वस्तुतः, खलु। गोत्रे इति आयाति, गोत्रे कुञ्जादिभ्यश्च पञ्। तर्हि गोत्रे एव अयमपि फक् कुतः न इति चेत् आरम्भसामर्थ्यात् अयं फक् तत्र यून्यपत्ये नाम युवापत्यार्थे एव भवति। एवं खलु। गोत्रार्थे न भवति इति नाम सूत्रारम्भसामर्थ्यात् इति। यतः गोत्रापत्यार्थे तु हरितादिगणे पठितेभ्यः शब्देभ्यः अनृष्यानन्तर्ये बिदादिभ्यो इत्यनेन सूत्रेण ऐ प्रत्ययः विहितः एव खलु अस्ति। गोत्रापत्यार्थः हारितः इत्यादिभिः शब्दैः लभ्यते एव खलु अर्थः, वा न वा? तर्हि अयन्तेभ्यः फकः किं प्रयोजनं? हरितादिभ्यः हारित इत्यादयः अयन्ताः ये शब्दाः सिद्ध्यन्ति गोत्रापत्यार्थे,
तर्हि गोत्रापत्यार्थे विद्यमानात् हारित इति शब्दात् पुनः फकविधानस्य किं प्रयोजनं? गोत्रापत्यार्थे एव फकप्रत्ययः पुनः विधातव्यः इति चेत् कुतः द्विरुक्तिः? अथवा गोत्रप्रत्ययान्तात् पुनः स्वार्थे गोत्रप्रत्ययः फक् इति क्रियते इति एतादृशः निर्देशोऽपि न लभ्यते। अतः अत्र सिद्धान्तः प्रतिपाद्यते। कः? नाम आरम्भसामर्थ्यात् एषः फक् युवापत्यार्थे बोध्यः, अन्यथा अनृष्यानन्तर्ये बिदादिभ्यो ञ् इत्यनेन ऐं गोत्रापत्यार्थे विधीयते एव खलु। तर्हि पुनः अञ् इति गोत्रप्रत्ययान्तात् पुनः गोत्रापत्यार्थे फकप्रत्ययः निष्प्रयोजकः खलु स्यात्। अतः तथापि हरितादिभ्यो ञः इत्यनेन अञ् इति गोत्रप्रत्ययान्तात् फक् इति आरभ्यते। स च फक् आरम्भसामर्थ्यात् तत्र ज्ञापयति यत् अत्र गोत्राधिकारस्य मध्ये अपि अयं फक् यः वर्तते सः गोत्रार्थेन युवापत्यार्थे वर्तते इत्यर्थः। एष सिद्धान्तः अत्र मूलकारेण अत्र उक्तः वर्तते। एतया पङ्क्त्या इह गोत्राधिकारेऽपि सामर्थ्यात् नाम आरम्भसामर्थ्यात् यून्ययं नाम युवापत्यार्थे अयं प्रत्ययः फक् हरितादिभ्यो यः इत्यनेन सूत्रेण यः विधीयमानः सः अवगन्तव्यः इत्यर्थः। अग्रे कथयति न तदेव यः विषयः उक्तः मया तं विषयम् अग्रे कथयति, अथवा यः सिद्धान्तः अग्रे स्फुटीकर्तव्यः वर्तते तस्य सिद्धान्तस्य स्पष्टीकरणं कथयति। किं कथयति तत् पश्यन्तु। न हि गोत्रात् अपरो गोत्रप्रत्ययः वा न वा? नाम गोत्रसंज्ञकात् अपरः गोत्रप्रत्ययः न भवितुमर्हति। कुतः? नियमः पठितः अस्ति अस्माभिः। कः सः नियमः? एको गोत्रे इति। तर्हि अनृष्यानन्तर्ये बिदादिभ्यो ञ् इत्यनेन अञ् इति प्रत्ययः हरितादिभ्यः गोत्रार्थे पठितः खलु, विहितः खलु, विधीयते खलु। अतः पुनः गोत्रान्तात् गोत्रसंज्ञकः प्रत्ययः फक् अत्र वक्तुं न शक्यते। कुतः? एको गोत्रे इति। अतः नाम मध्ये हरितादिभ्यो ञः इति सूत्रस्य आरम्भसामर्थ्यात् अत्र ज्ञायते यत् एष फक् युवापत्यार्थे वर्तते इति। अग्रे कथयति मूले पश्यन्तु। बिदाद्यन्तरगणो हरितादिः नाम बिदादिगणः यः वर्तते तस्य गणस्य अन्तः नाम अवान्तरगणः अयं वर्तते। कः गणः? हरितादिगणः इति। यथा सर्वादिगणः वर्तते तस्मिन् अन्तः त्यदादिगणः भवति, सः अवान्तरगणः। तद्वद् अत्रापि इत्यर्थः। अतः एव आदौ एव तद्गणे पठितानां शब्दानाम् अस्माभिः स्पष्टता कृता इति। एतावान् विशेषः कश्चन वर्तते अत्र हरितादिभ्यो ञः इति सूत्रे। समीचीनम्। अग्रे सूत्रम् अस्माभिः पठिष्यते। यञोश्च इति। तच्च सूत्रं वयम् अग्रिमे पाठे पठिष्यामः। अद्य तावत् अस्माभिः एतावनी एव सूत्राणि अत्र पठितानि। गोत्रे कुञ्जादिभ्यश्च फञ् व्रातच्फयोरस्त्रियां नडादिभ्यः फक् हरितादिभ्यो ञः इति च। ञञोश्च इति सूत्रादारभ्य अग्रिमे पाठे अस्माभिः विषयः द्रक्ष्यते। इत्येवञ्च तद्धितेषु विद्यमानस्य अपत्याधिकारप्रकरणस्य तत्र 17 पाठः अपि सम्पन्नतां गतः।
अत्रैव मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य वृत्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।